दुर्गा कवचम्। श्रीनारद उवाच भगवन् सर्वधर्मज्ञ सर्वज्ञानविशारद ब्रह्माण्डमोहनं नाम प्रकृते कवचं वद। श्रीनारायण उवाच शृणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभम्। श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा। ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा। त्रिपुरारिश्च यदत्वा जगान त्रिपुरं पुरा। मुमोच ब्रह्मा यद्रुत्वा मधुकैटभयोर्भयात् सज्जहार रक्तबीजं यद्दत्वा भद्रकालिका। यद्दत्वा हि महेन्द्रश्च सम्प्राप कमलालयां। यद्दत्वा च महायोद्धा बाणः शत्रुभयङ्करः। यद्दत्वा शिवतुल्यश्च दुर्वासा ज्ञानिनां वरः। ॐ दुर्गे चिततुर्यन्तः स्वाहान्तो मे शिरोवतु। मन्त्रः षडक्षरोऽयं च भक्तानां कल्पपादपः। विचारो नास्ति वेदे च ग्रहणेस्य मनोर्मुने। मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवेन्नरः। मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः। ॐ दुर्गे इति कण्ठं तु मन्त्र पातु सदा मम। ॐ ह्रीं श्रीमती मन्त्रोऽयं स्कन्दं पातु निरन्तरम्। ह्रीं श्रीं क्लीमति पृष्ठं च पातु मे सर्वतः सदा। ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम्। ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा। प्राच्यां मां पातु प्रकृतिः पातु वह्नौ च चण्डिका। दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी। वारुण्यां पातु वाराही वायव्यां सर्वमङ्गला। उत्तरे वैष्णवी पातु ततेशान्यां शिवप्रिया। जले स्थले चान्तरिक्षे पातु मां जगदम्बिका। इति ते कथितं वत्स कवचं च सुदुर्लभं। यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यर्च्य विधिवत् वस्त्रालङ्कारचन्दनैः। कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः। स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे। यत्फलं लभते लोकस्तदेतद्वारणे मुने। पञ्चलक्ष जपेनैव सिद्धमेतद्भवेत् ध्रुवं। लोके च सिद्धकवचो नावसीदति सङ्कटे। न तस्य मृत्युर्भवति जले वह्नौ विषे ज्वरे। जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी। यदि स्यात् सिद्धकवचो विष्णुतुल्यो भवेत् ध्रुवम्।